सुभ्वा कामदोक्षः स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षे यमामृतात् विसर्जनं। गच्छ गच्छ सुराश्रेष्ठाः स्वस्थाने परमेश्वरा यत्र ब्रह्मादयो देवाः तत्र गच्छ हुताशना। यान्तु देवगणा सर्वे पूजामानाय मामके इष्टकाम समिध्यर्थां पुनरागमनाय च पुनरागमनाय च पुनरागमनाय च। बोलिए श्री यज्ञनारायण भगवान की जय। ओम तत्सत् श्री ब्रह्मार्पणमस्तु।